नामदेस्य धनारायण नामदेस्य कुंटकुलगोत्रस्य सत्यनारायण नामदेस्य अरुणा नामदेस्य परमेश्वरगोत्रस्य विनयकुमार नामदेस्य मोदी नामदेस्य चंद्रकुलगोत्रस्य विश्वनाथ सुरेंद्र नामदेस्य निर्मला नामदेस्य परमेश्वरगोत्रस्य लक्ष्मीनारायण नामदेस्य वरलक्ष्मी नामदेस्य कुशकुलगोत्रस्य विनोद कुमार नामदेस्य स्वाति नामदेस्य विक्रमगोत्रस्य सुरेश नामदेस्य श्रीश नामदेस्य गौरकुलगोत्रस्य वेंकटेश नामदेस्य भाग्यलक्ष्मी नामदेस्य विश्वाकुलगोत्रस्य आसुरपुत्र नामदेस्य रमा नामदेस्य फणीन्द्रगोत्रस्य नरसिंहाराव नामदेस्य वाणीश्री नामदेस्य पुण्यश्रीगोत्रस्य नरेश कुमार नामदेस्य रागलक्ष्मी नामदेस्य नाभिलगोत्रस्य नरेश कुमार नामदेस्य श्रीवारी नामदेस्य नाभिलगोत्रस्य सुधाकरगुप्ता नामदेस्य ईश्वरी नामदेस्य यलिशट्टगोत्रस्य भीष्मा नामदेस्य सकलादेवी नामदेस्य श्रीशट्टगोत्रस्य सूर्यनारायण नामदेस्य विजय नामदेस्य विघ्नगोत्रस्य षण्णकेशव नामदेस्य राधा नामदेस्य मनोगोत्रस्य नामदेस्य नामदेस्य विघ्नगोत्रस्य नामदेस्य आदि नामदेस्य नामदेस्य नरेश नामदेस्य मानसा नामदेस्य मनोगोत्रस्य नामदेस्य चंद्रगोत्रस्य नामदेस्य श्री नामदेस्य शांतगोत्रस्य वीरेन्द्र नामदेस्य नवलक्ष्मी नामदेस्य रघुगोत्रस्य राममोहन नामदेस्य देवता नामदेस्य पुण्यश्रीगोत्रस्य हरीश नामदेस्य हरिका नामदेस्य ज्ञानगोत्रस्य सूर्यनारायण नामदेस्य सर्वपारायण नामदेस्य सौभद्र नामदेस्य मोदगोत्रस्य आदिलक्ष्मी नामदेस्य संजीव नामदेस्य हिमंजु नामदेस्य सात्विक नामदेस्य निहान नामदेस्य भारद्वाजगोत्रोद्भवस्य हिरण्मयी नामदेस्य नायुड नामदेस्य भारद्वाजगोत्रोद्भवस्य कृष्णफल नामदेस्य ललिता सूर्यप्रभा नामदेस्य नामदेस्य श्री आदित्य नामदेस्य विविधगोत्रोद्भवस्य फणीन्द्रमाला नामदेस्य हेमलता नामदेस्य नागप्रभनामदेस्य नागप्रद्युम्न नामदेस्य हरिसिद्धगोत्रोद्भवस्य सर्वेश्वर नामदेस्य राजेश्वरी नामदेस्य शीतमर्षण गोत्रोद्भवस्य पवन कुमार नामदेस्य राधा पावनी नामदेस्य वेंकटहर्षिणी नामदेस्य भास्या नामदेस्य मौंजकुलगोत्रोद्भवस्य किरण कुमार नामदेस्य संध्या नामदेस्य अनंतकुलगोत्रोद्भवस्य सुधीर बाबू नामदेस्य लक्ष्मी तुलसी नामदेस्य मूलकुलगोत्रोद्भवस्य विद्यासागर नामदेस्य उमाराणी नामदेस्य शांतकुलगोत्रोद्भवस्य बेस्तवेमुल सुदर्शन नामदेस्य ज्योति नामदेस्य सुधीर गुप्ता नामदेस्य सुजिता नामदेस्य भास्कर राव नामदेस्य मारम भास्कर राव नामदेस्य नंदिनी नामदेस्य यलिशट्टगोत्रोद्भवस्य शिव मंजुनाथ नामदेस्य सुनीता नामदेस्य मोरकुलगोत्रोद्भवस्य फणीन्द्र नामदेस्य सुप्रजा नामदेस्य अन्नपूर्णा नामदेस्य पेट्टुल्लगोत्रोद्भवस्य चैतन्य अमरनेनि चैतन्य अमरनेनि चैतन्य नामदेस्य नरसिंहाराव नामदेस्य मोक्षश्री नामदेस्य श्रीलकुलगोत्रोद्भवस्य वेंकटेश्वरराव नामदेस्य सत्यवती नामदेस्य रविकुमार नामदेस्य राधिका नामदेस्य सहाकुटुंबानां ఇంకెవరైనా గోత్ర నంబర్ రాకపోతే వారి యొక్క గోత్రాన్ని వారి యొక్క నామధేయాలను కూడా ఇంటి పేరు వాళ్ళని కూడా చెప్పుకోండి. అందరూ కూడా సహా కుటుంబానాం ఆయుష్యాభివృద్ధ్యర్థం ఒట్టివేల గోత్రోద్భవस्य ఆదిత్య నామదేस्य రమ్య నామదేस्य అదమ్య నామదేस्य సహా కుటుంబానాం ఆయుష్యాభివృద్ధ్యర్థం అందరూ కూడా మమ అనుకోండి. క్షేమస్తేమధేయస్తైర్వీర్యవిజయ అభయాయువారోగ్యేశ్వర్యాభివృద్ధ్యర్థం